अथ साधनपादः तपः स्वाध्याय ईश्वरप्रणिधानानि क्रियायोगः समाधिभावनार्थः क्लेशतनुकरणार्थश्च अविद्या अस्मिता राग द्वेष अभिनिवेशाः क्लेशाः अविद्या क्षेत्रम् उत्तरेषां प्रसुप्त तनु विच्छिन्न उदाराणाम् अनित्य अशुचि दुःख अनात्मसु नित्य शुचि सुख आत्मख्यातिः अविद्या दृग्दर्शनशक्त्योः एकात्मता इव अस्मिता सुखानुषयी रागः दुःखानुषयी द्वेषः स्वरसवाही विदुषोऽपि समारूढः अभिनिवेशः ते प्रतिप्रसवहेयाः सूक्ष्माः ध्यानहेयाः तद्वृत्तयः क्लेशमूलः कर्माशयो दृष्टादृष्टजन्म वेदनीयः सति मूले तद्विपाको जात्यायुर्भोगाः ते ह्लादपरितापफलाः पुण्यापुण्यहेतुत्वात् परिणामतापसंस्कारदुःखैः गुणवृत्तिविरोधाच्च दुःखमेव सर्वं विवेकिनः हेयं दुःखमनागतम् द्रष्टृदृश्ययोः संयोगो हेयहेतुः प्रकाशक्रियास्थितिशीलं भूतेन्द्रियात्मकं भोगापवर्गार्थं दृश्यं विशेषाविशेषलिङ्गमात्रालिङ्गानि गुणपर्वाणि द्रष्टादृशिमात्रः शुद्धोऽपि प्रत्ययानुपश्यः तदर्थ एव दृश्यस्य आत्मा कृतार्थं प्रतिनष्टम् अपि अनष्टं तदन्यसाधारणत्वात् स्वस्वामिशक्त्योः स्वरूपोपलब्धिहेतुः संयोगः तस्य हेतुः अविद्या तदभावात् संयोगाभावो हानं
tadrusheh kaivalyam vivekakhyatihi aviplava hanopayaha tasya saptadha prantabhumihi prajna yoganganushthanat ashuddhikshaye jnanadeeptihi avivekakhyateh yama niyama asana pranayama.